आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। रविस्तोत्रं जपाकुसुमसंकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। चन्द्रस्तोत्रं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं सिंहोर्मकुटभूषणम्। कुजस्तोत्रं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। बुधस्तोत्रं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। गुरुस्तोत्रं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। शुक्रस्तोत्रं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। शनिस्तोत्रं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। राहुस्तोत्रम् अर्धकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। केतुस्तोत्रं फलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। रविस्तोत्रं जपाकुसुमसंकाशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापाघ्नं प्रणतोऽस्मि दिवाकरम्। चन्द्रस्तोत्रं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं सिंहोर्मकुटभूषणम्। कुजस्तोत्रं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं
कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। बुधस्तोत्रम् प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। गुरुस्तोत्रम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। शुक्रस्तोत्रम् हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। शनिस्तोत्रम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। राहुस्तोत्रम् अर्धकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। केतुस्तोत्रं फलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जं वायुराकाशमेव च प्रभुस्त्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं लोककर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। श्रीविष्णुं जगतां नाथं ज्ञानविज्ञानमोक्षदं
महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडप्रणाशनम्। अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। अमिषं मधुपानं च यः करोति रवेद्धिने। सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता। स्त्रीतैलमधुमांसानि ये त्यजन्ति रवेर्धिने। न व्याधिशोक दारिद्र्यं सूर्यलोकं स गच्छति।